राष्ट्रपतिः द्रौपदी मुर्मुः गुजरातस्य द्विदिवसीयायां यात्रायाम् अद्य अहमदाबादे साबरमती आश्रमं गमिष्यति। स्वास्थ्य सेचन विमानपत्तन विकासेन समं नैकानां विकास परियोजनानां शुभारम्भं शिलान्यासं च विधास्यति। गृहमन्त्री अमित शाह अद्य जम्मूकश्मीरस्य त्रिदिवसीयायां यात्रायामस्ति। आगामिषु दिवसेषु राजौरी बारामूला क्षेत्रयोः जनसभाः सम्बोधयिष्यति। रक्षामन्त्री अद्य जोधपुर नगरस्य यात्रायां प्रथमं स्वदेशी लघुभार संघात विमानं सेनायां सम्मेलितुम् आयोक्ष्यमाणे समारोहे उपस्थितो भविष्यति। विमानमिदं पश्चिमसीम्नि अवैध प्रवेशम् आतङ्कवादं च निरोद्धुं साहाय्यं करिष्यति। बिहारस्य महासंयुति प्रशासने कृषिमन्त्रिणा सुधाकर सिंहेन त्यागपत्रं प्रदत्तम्। स्वीयं विभागं भ्रष्टाचारम् आरोपयता सुधाकर सिंहेन प्रशासनं निन्दितम्। भारतीय जनता पार्टीति दलेन नीतीश प्रशासनम् आलोचितम्। इंडोनेशियायां पादकन्दुकद्वन्द्वे जाते एकस्मिन् सन्त्रासे 25,000 जनाः मृत्युमुपगताः, 20,300 संख्याकाः जनाः व्रणिताश्च। इंडोनेशियायाः पादकन्दुकसङ्घेन घटनायाः निरीक्षणम् आरब्धम्। फीफा इत्यस्य अध्यक्षेण दिवसोऽयं कृष्णदिवसो घोषितः। सूर्यकुमार केएल राहुलयोः अर्धशतकैः भारतेन 20-20 श्रृङ्खलायाः द्वितीये द्वन्द्वे दक्षिणाफ्रिकादलं 16 धावनाङ्कैः पराजितम्। श्रृङ्खलायाम् अग्रत्वं भजते भारतीयं दलम्। 20-20 गृहशृङ्खलायाम् अफ्रीकादलविरुद्धं भारतस्य अयं प्रथमो विजयः। षट्त्रिंशत्तमासु राष्ट्रियक्रीडासु अद्य रोईंग स्पर्धाः लक्ष्यभेदन स्पर्धाः क्रीडिष्यन्ते। तत्रैव यः पुरुषाणां दीर्घकूर्दन स्पर्धायां राष्ट्रमण्डलक्रीडानां विजेतारं मुरली श्रीशंकरं पराजित्य जेसुबिन एल्ड्रिनः स्वर्णपदकं विजितवान्। महाअष्टमी अवसरे अद्य मन्दिरेषु भक्तानां महदुपस्थितिः। राष्ट्रपतिना देशवासिभ्यः शुभकामनाः प्रदत्ताः। अस्मिन् दिवसे देव्याः दुर्गायाः अष्टमः स्वरूपः विशेषरूपेण अर्च्यते। अभिवादये, अहमस्मि प्रज्ञा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विशदीकृताः वार्ताः। राष्ट्रपतिः द्रौपदी मुर्मुः अद्यारभ्य द्विदिवसीय यात्रारता भविष्यति। राष्ट्रपतिरूपेण तस्याः इयं प्रथमा गुजरात यात्रा भविष्यति। राष्ट्रपतिः अद्य अहमदाबादे साबरमती आश्रमं प्राप्य स्वयात्रारम्भं करिष्यति। अनन्तरं राष्ट्रपतिः गान्धीनगरे स्वास्थ्य सेचन जलापूर्ति पत्तन विकास सम्बद्धानां विविध परियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। सायंकाले राष्ट्रपतिः गान्धीनगरे तस्याः एव सम्माने गुजरात प्रशासनद्वारा आयोजिते एकस्मिन् स्वागत समारोहे भागं ग्रहीष्यति। श्वः राष्ट्रपतिः महिलाद्यमेभ्यः गुजरात विश्वविद्यालयस्य हर स्टार्ट इति उपक्रमस्य शुभारम्भं विधास्यति। अपि च अस्मिन् विश्वविद्यालये शिक्षा आदिवासी विकास सम्बद्धानां नैकासां परियोजनानाम् आधारशिलामपि स्थापयिष्यति। केन्द्रीय गृहमन्त्री अमित शाह त्रिदिवसीयायां यात्रायाम् अद्य सायंकाले जम्मूं प्राप्स्यति। स्वीय यात्रायां गृहमन्त्री विकासस्य कृते परियोजनाः घोषयिष्यति। गृहमन्त्री अमित शाह उद्यमिजनैः विविधानां संघटनानां प्रतिनिधिमण्डलेनापि सह संवदिष्यति। श्वः अमित शाह मातुः वैष्णोदेव्याः अर्चनानन्तरं राजौरी क्षेत्रे जनसभां सम्बोधयिष्यति। अमित शाह विधि व्यवस्थाम् आतंकी घटनाः अपि समीक्षिष्यति। केन्द्रीय गृहमन्त्रिणः यात्रामुपलक्ष्य जम्मू प्रदेशे सुरक्षायै व्यवस्था सज्जीकृता।
रक्षामन्त्रिणः राजनाथसिंहस्य उपस्थितौ अद्य भारतीय वायुसेनायां LCH इति प्रथमं स्वदेशी लघुभार संघात विमानम् आधिकारिकरूपेण जोधपुर वायुसेनायां सम्मिलितो भविष्यति। पाकिस्तान भारतयोः सीम्नि भारतीय वायुसेनायाः विमानमिदं पश्चिमसीम्नि अवैध प्रवेशम् आतङ्कवादञ्च निरोद्धुं साहाय्यं करिष्यति। विमानमिदं हिन्दुस्तान एरोनॉटिकल लिमिटेड इत्यनेन भारते एव विरचितम्। विमानमिदम् अधुना यावत् लघुतरम् आक्रामकं विमानमस्ति। अस्य भारः 5,000 किलोमीटरः अस्ति। अस्मिन् 700 किलोमीटरस्य प्रक्षेपास्त्रं संयोजितुमपि व्यवस्था वर्तते। विमानमिदं विश्वस्य घातकतमेषु विमानेषु एकमस्ति, यतो हि 15,000 फीट उच्चैः स्थित्वा अपि इदं कार्यं करोति। एतदतिरिच्य भारतीय वायुसेनायाम् अमेरिकादेशस्य बोइंग AHE अपाचे इति विमानमपि अस्ति। बिहारप्रदेशस्य कृषिमन्त्रिणा सुधाकर सिंहेन त्यागपत्रं प्रदत्तम्। महासंयुतेः सर्वकारे राष्ट्रिय जनतादलस्य मन्त्री सुधाकर सिंहेन भ्रष्टाचारम् आरोपयता स्वीय प्रशासनं विनिन्दितम्। सुधाकर सिंहस्य पिता राष्ट्रिय जनतादलस्य प्रदेशाध्यक्षः जगदानंद सिंहः प्रमाणीकुर्वन्निदम् अकथयत् कृषिमन्त्रिणा कृषकेभ्यः त्यागपत्रं प्रदत्तम्। निर्णयानन्तरं भारतीय जनता पार्टीति दलेन सततं नीतीश प्रशासनं कट्वालोच्यते। तेन कथितं यत् प्रशासन विरोधे सत्यवादनस्य दण्डः सुधाकर सिंहेन प्राप्यते। भारतीय जनता पार्टीति दलानुसारं राष्ट्रिय जनतादलम् अनयोर्मध्ये प्रशासनस्य कृते दौर्मद्यं प्रचलति। नवदिल्ल्याः विज्ञानभवने राष्ट्रपितुः महात्मा गान्धिनः जन्मतिथौ राष्ट्रपतिः द्रौपदी मुर्मुः स्वच्छता पुरस्कारान् प्रादात्। राष्ट्रपतिना 7 पुरस्काराः स्वच्छता सर्वेक्षणाय तथा 5 पुरस्काराः जल जीवनाभियानस्य कार्यदक्षता मूल्यांकन क्षेत्रे प्रदत्ताः। बृहत् प्रदेशेषु तेलंगाना प्रथमोऽस्ति। केन्द्रशासितेषु लघुप्रदेशेषु च अंडमानस्य कृते प्रथमः पुरस्कारः प्रदत्तः। राष्ट्रपतिः अवोचत् स्वच्छ भारताभियानं देशाय वररूपेण सिद्धमस्ति। कार्यदक्षता मूल्यांकने प्रथमे स्थाने पुडुचेरी वर्तते। राष्ट्रपतिना सर्वेभ्यः पुरस्कार विजेतृभ्यः वर्धापनानि कथितानि। स्वच्छतायै राष्ट्रपितुः अवदानं च स्मृतम्। केन्द्रीय जलशक्ति मन्त्रिणा गजेन्द्र सिंह शेखावतेन स्वच्छतायाः अन्येषु प्रभागेषु प्रदेशेभ्यः पुरस्काराः प्रदत्ताः। केन्द्रीय मन्त्री अकथयत् महात्मा गान्धिना स्वीये जीवने स्वातन्त्र्याद् स्वच्छतायै प्राथम्यं दत्तम्। अद्यापि देशः तस्मिन्नेव पथि प्रचलति। ये खुशी की बात है कि इस मिशन के द्वारा भारत ने वर्ष 2015 से संयुक्त राष्ट्र द्वारा निर्धारित सस्टेनेबल डेवलपमेंट गोल 6 को 2030 की समय सीमा से 11 वर्षों पूर्व ही प्राप्त कर लिए। गांव में वर्षों से जमे हुए पुराने कचरे और स्थानों की सफाई पर जिस तरह से काम किया गया, मैं आज आप सबके सामने प्रसन्नता पूर्वक कह सकता हूं कि इस 15 दिन के इस पखवाड़े, इस अभियान में, स्वच्छता ही सेवा के इस कार्यक्रम में देश भर में लगभग 8 करोड़ 18 लाख लोगों ने अपनी भागीदारी को सुनिश्चित किया। इंडोनेशियायाः पूर्वी जावा इत्यस्मिन् प्रान्ते पादकन्दुक क्रीडान्तर्गतं संक्षोभः जातः, यस्मिन् 25,100 जनाः हताः। पूर्वी जावा प्रान्तस्य आरक्षि प्रमुखः कथितवान् यत् जनसम्मर्दे पादोद्धूतकारणात् न्यूनातिन्यूनम् 80,100 जनाः व्रणिताः। इंडोनेशियायाः शीर्षसमितिः BRI समितिः इत्यनया सप्ताहपर्यन्तं क्रीडाः स्थगिताः। पीडितेभ्यः श्रद्धाञ्जलिं प्रदातुं समर्थकैः क्रीडाक्षेत्रात् बहिः मोमवर्तिकाः ज्वालिताः। भारत दक्षिणाफ्रिकयोः मध्ये जायमानायाः 20-20 त्रिद्वन्द्वानां श्रृङ्खलायाः द्वितीयः द्वन्द्वः भारतं 16 धावनाङ्कैः विजितवत्। भारतदलं दक्षिणाफ्रिकादलस्य पुरतः 38,200 धावनाङ्कानां लक्ष्यम् उपस्थापितवत्। प्रत्युत्तरे दक्षिणाफ्रिकादलं केवलं 21,200 धावनाङ्कानेव उपार्जितवत्।
दक्षिणाफ्रिका दलात् डेविड मिलरः सर्वाधिकधावनाङ्कान् 100 इति समर्जितवान्। गुजराते जायमानासु राष्ट्रियक्रीडासु नैकाः स्पर्धाः क्रीडिष्यन्ति। प्रतिस्पर्धायाम् अद्य दीर्घलङ्घनं, पोल वॉल्ट, डिस्कस् थ्रो इत्येतेषां कृते अन्तिमो द्वन्द्वः भविष्यति। महिला पुरुषयोः 10,000 मीटर् मितात्मिकायाः धावनस्पर्धाः अपि आयोक्ष्यते। तत्रैव द्विचक्रिका स्पर्धा, लक्ष्यभेदस्पर्धा, रोइंग स्पर्धा चापि क्रीडिष्यन्ति। गांधी जयन्त्यावसरे रविवासरे दिल्ल्यां फिट इंडिया फ्रीडम रन 3.0 इति कार्यक्रमस्य शुभारम्भः जातः। अस्य प्रारम्भः दिल्ल्याः मेजर ध्यानचंद राष्ट्रिय क्रीडाङ्गणे अभूत्। केन्द्रीय मन्त्री किरण रिजिजू, अनुराग ठाकुरः च अस्य प्रारम्भं कृतवन्तौ। अस्मिन् अवसरे केन्द्रीय मन्त्री अनुराग ठाकुरः प्रावोचत् यत् स्वास्थ्य भारतमेव समर्थम्, आत्मनिर्भरं, नूतनं च भारतं भवितुमर्हति। तेन सर्वेपि जनाः अमुं जनान्दोलनं कर्तुं प्रार्थिताः। अपि च सः प्रतिदिनम् अर्धहोरावधौ व्यायामकरणाय आग्रहं कृतवान्। प्रधानमंत्री नरेंद्र मोदी जी ने स्वच्छता और फिटनेस, ये दोनों पे जो जागरूकता खड़ी की है, उसके कारण आज देश का युवा फिट इंडिया फ्रीडम रन 3.0 में तो भाग ले ही रहा है, फिट इंडिया प्लॉग रन में भी भाग ले रहा है। स्वच्छता को भी बढ़ा रहे हैं ताकि जागरूकता और बढ़े, और दौड़ के साथ साथ फिटनेस का डोज आधा घंटा रोज, इसको भी कर रहे हैं। शारदीय नवरात्र्याम् अद्य महादुर्गाष्टमी वर्तते। मन्दिरेषु प्रातःकालादेव भक्तानाम् उपस्थितिः दृश्यते। अद्य देव्याः दुर्गायाः अष्टमस्वरूपस्य महागौरीरूपस्य विशेष पूजार्चना विधास्यते। सममेव अस्मिन् अवसरे दुर्गापूजास्थलेषु दुर्गादेव्याः विशेषाराधना अपि क्रियते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।